गजाननयुतं गणेश्वरं गजाननयुतं गणेश्वरं गजाननयुतं गणेश्वरं गजाननयुतं गणेश्वरं भजामि सततं सुरेश्वरं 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 गजाननयुतं गणेश्वरं अजेन्द्र पूजित विघ्नेश्वरं अजेन्द्र पूजित विघ्नेश्वरं अजेन्द्र पूजित विघ्नेश्वरं गणादिसन्नुत पदपद्मकरम् अजेन्द्र पूजित विघ्नेश्वरं गणादिसन्नुत पदपद्मकरं कुञ्जरभञ्जनचतुरतरकरं कुञ्जरभञ्जनचतुरतरकरं गुरुगुहाग्रजं प्रणवाकारं कुञ्जरभञ्जनचतुरतरकरं गुरुगुहाग्रजं प्रणवाकारं गजाननयुतं गणेश्वरं भजामि सततं सुरेश्वरं गजाननयुतं गणेश्वरं धन्यवादः। वदतु संस्कृत भाषा पठतु पठतु संस्कृत भाषा लिखतु लिखतु संस्कृत भाषा। रे तिष्ठ तिष्ठ भवन्तः के वयं संस्कृत छात्राः। कुत्र गमनम्? अक्षरम्। अक्षरं किं तद्? अक्षरं संस्कृतभारत्याः अङ्गः। ओ तत्र किं भवति? तत्र बालकेन्द्रं प्रचलति। बालकेन्द्रं वा? आम्, श्रीकृष्ण संस्कृत बालकेन्द्रम्। ओहो, तत्र किं कुर्वन्ति? बालकेन्द्रे बालानां कृते श्लोकं पाठयन्ति, संस्कृतगीतं पाठयन्ति, संस्कृतसम्भाषणम् अपि पाठयन्ति। ओ उत्तमम् उत्तमम्। अद्य भवन्तः सर्वे सिद्धा भूत्वा अक्षरं किमर्थं गच्छन्तः सन्ति? अद्य श्रीकृष्ण संस्कृत बालकेन्द्रस्य वार्षिकोत्सवः अतः। तत्र किं भवति? तत्र बालाः नृत्यं कुर्वन्ति, तत्र बालाः गीतं गायन्ति, तत्र बालाः नाटकं प्रदर्शयन्ति। भवान् अपि आगच्छतु। एवमेव आगच्छामि वा? अवश्यम् आगच्छन्तु। अहं गच्छामि। भवन्तः अपि आगच्छन्तु। महोदय आगच्छन्तु।
दीपज्वालनं कृत्वा कार्यक्रमस्य उद्घाटनं